ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारे त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव
सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च
गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु
शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी
त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा
शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः
शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु
शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवौ सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी
त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः
सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च
गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकराः भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारी भानु
शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशी भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी
त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः सर्वे ग्रहाः शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतवः
सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा भवन्तु। ब्रह्मा मुरारी त्रिपुरान्तकारे भानु शशि भूमिसुतो बुधश्च गुरुश्च शुक्रः शनिराहुकेतव सर्वे ग्रहा शान्तिकरा